श्रीगुरुभ्यो नमः। हरिः ओम्। पान्तस्मान् पुरुहूतवैरिबलवन्मातङ्गमाद्यद्घटा कुम्भोच्चाद्रिविपाटनाधिकपटुप्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुनखरादारितारातिदूर प्रध्वस्तध्वान्तशान्तप्रविततमनसा भावितानाकिवृन्दैः लक्ष्मीकान्तसमन्ततोऽपि कलयन्नैवेशितुस्ते समम् पश्याम्युत्तमवस्तु दूरतरतोपास्तम् रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्फुलिङ्गभसिता ब्रह्मेश चक्रोत्कराः। हरिः ओम्। श्रीमद्विष्वङ्घ्रिनिष्ठा अतिगुणगुरुतव श्रीमदानन्दतीर्थ त्रैलोक्याचार्यपादोज्ज्वलजलजलसत्पांसवोऽस्मान् पुनन्तु वाचाम् यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दु ज्योत्स्ना भद्रस्मितः श्रीधवलितककुभा प्रेमभारम् बभार उत्कण्ठा कुण्ठकोलाहलजवविदिताजस्रसेवानुवृद्ध प्राज्ञात्मज्ञानभूताम् धतमसतु मनो मौलिरत्नावलीनाम् भक्त्युद्रेकावगाढप्रघटनसघटात्कारसङ्गृह्यमाण प्रान्तः प्राघ्र्याङ्घ्रिपीठोत्थितकनकरजः पिञ्जरारञ्जिताशाः जन्माधिव्याध्युपाधिप्रतिहति विरह प्रापकाणाम् गुणानाम् अग्र्याणामर्पकाणाम्